ॐ श्रीपरमात्मने नमः अथ गीताध्यानम् ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणी नमोऽस्तु ते व्यासविशालबुद्धे फुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयप्रदीपः प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः वसुधेवसुतं देवं कंसचाणूरमर्धनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुम् भीष्मद्रोणतटा जयद्रथ जला गान्धारनीलोत्पला शल्यग्राहवती कृपेन वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तकः केशवः पराशर्य वचस् सरोजम ममलम् गीतार्थ तो सारी पराशर्य वचस् सरोजम ममलम् गीतार्थ गंधोोत्कटम् लोके सज्जन शक्पदय रह పే పీయమానం ముదా భూయాద్భారతకజం కలిమప్రధ్వంసి మూకంకరీ వాచాం పంగుల్లంఘయతే గిరిం యత్పాతమహ వందే పరమానంద మాధవం గీతా శాస్త్రమిదం పుణ్యం ప్రయతః పుమాన్ విష్ణో पदमोति भयशोकावर्जित गीताध्ययनशील प्राणायाम पर नी पापा पूर्वजन्मता च मल निर्मोचन दिने दिने सकृदीता भसीद्यानम संसारमलनाशनम गीता सुगीता कर्तव्या किम शास्त्र विस्तर या स्वयं पद्मनाभ से मुख पद्मात भारतामृत सर्वस्व विष्णोक्सृत गीता गंगोदक पीवा पुनर्जन्म नीचे सर्वोपनिषद गाव दोग्ध गोपाल नंदन पार्थो वत्सुधीर्भोक्ता दुग्धं गीतामृतं महत् एकं शास्त्रं देवकी पुत्र गीतं एको देवो देवकी पुत्र एको मंत्रस्तस्य नामानि यानि देवं देवस्य सेवा शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनै योगिरुद्यानगम्यं वन्दे विष्णुं भोभयहरं सर्वलोकैकनाथं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः सुन्वन्ति दिव्यैस्तवैः वेदैस्तांगपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थित तद्गतेन मनसा पश्यन्ति यै योगिनः यस्यां तन्न नमः